उपविश संघटने बहूनि उत्तरदायित्वानि भवन्ति। अतः तस्य उत्तरदायित्वस्य निर्वहणम् अस्माभिः करणीयं भवति। तस्य उत्तरदायित्वस्य कार्याणि कानि इति विषयेपि एक सामान्य स्पष्टता भवति चेत् आनुकूल्यम् इति मनसि निधाय 21 उत्तरदायित्वानां कार्याणाम् एकं लघु पुस्तकं रूपेण किञ्चित् मुद्रितमस्ति। तत् इदानीम् अग्रिमसत्रे सर्वेभ्यः अपि दीयते। तस्य अवलोकनं वयं रात्रिसमये किञ्चित् अवलोकनं कर्तुं शक्नुमः। अग्रे तस्य कार्यक्षेत्रे तस्य उपयोगः अपि भवितुम् अर्हति। नमः सर्वेभ्यः। अस्मिन् सत्रे भवतः सर्वान् अभिनन्दामि। बौद्धिकेऽस्मिन् सत्रे अस्माकं सर्वेषां मार्गदर्शनं कर्तुं कश्चन विशिष्टः अस्माभिः सम्प्राप्तः अस्ति। यद्यपि अस्माभिः सर्वैरपि सुपरिचितः एष महाभागः, तथापि महोदयस्य परिचयं कारयितुम् अहम् उत्सहे। अस्माकं मध्ये मञ्चे विराजमानः अस्ति श्रीमान् सुरेश सोनी महोदयः। एष महोदयः मध्यप्रदेशस्य राजगढ़ जनपदे ब्यावरा नगरे जन्म प्राप्तवान्। राजनीतिविज्ञानविषये स्नातकोत्तरोपाधिः महोदयेन लब्धः। तदनन्तरम् अध्ययनं समाप्य स्वकीयं सम्पूर्णं जीवनं राष्ट्राय समर्पितवान्। राष्ट्रीय स्वयंसेवकसङ्घस्य विगतेभ्यः 5 दशकेभ्यः महोदयः प्रचारकः अस्ति। महोदयः एकः सुप्रतिष्ठितः चिन्तकः, दार्शनिकः। भारतीय विज्ञान परंपरा क्षेत्रे महोदयस्य सुगभीरम् अध्ययनं वर्तते। अनेकानि पुस्तकानि महोदयेन लिखितानि। महोदयस्य पुस्तकानि पठित्वा मादृशाः अनेके कार्यकर्तारः प्रेरणां प्राप्तवन्तः सन्ति। इंदौर महानगरतः स्वकीयं प्रचारकजीवनम् आरब्धवान् एष महोदयः राष्ट्रीय स्वयंसेवकसङ्घस्य सह सरकार्यवाहरूपेण अपि उत्तरदायित्वं निर्वृढवान्। सम्प्रति राष्ट्रीय स्वयंसेवकसङ्घस्य अखिल भारत कार्यकारिणी सदस्यः अस्ति। महोदयस्य केन्द्रं देहली वर्तते। संस्कृतभारत्याः अस्माकं सम्पर्काधिकारी महोदयः अस्ति। अहं महोदयाय हार्दं स्वागतं वदामि। महोदयेन सह एव मञ्चे उपविष्टः अस्ति संस्कृतभारत्याः अखिल भारतीयः अध्यक्षः प्रोफेसर् गोपबन्धु मिश्रवर्यः। सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचरः एष महाभागः। काशी हिंदू विश्वविद्यालये व्याकरण विभागे आचार्यः अस्ति। महोदयाय अपि हार्दं स्वागतं वदामि। मान्यस्य सुरेश सोनी वर्यस्य स्वागतं विधातुम् अत्र कश्चन विशिष्टः उपलब्धः अस्ति। श्रीमान् सुरेश शेणै महोदयः। श्रीमान् सुरेश शेणै महोदयः कर्नाटकस्थस्य मंगलौर नगरस्य निवासी अस्ति। केनरा बैंक वित्तकोशे प्रधान प्रबंधकत्वेन कार्यं कृत्वा 2011 वर्षे सेवानिवृत्तः सञ्जातः। महोदयः मञ्जेश्वरे श्री अनन्तेश्वर देवालये 5 वर्षेभ्यः स्वसमुदायस्य देवालये सेवारतः अस्ति। श्री काशीमठ संस्थानस्य वाराणसी हरिद्वारं बद्रीनाथः इत्येतेषु न्यासीरूपेण कार्यं पश्यति। तथैव श्री वेदव्यास चैरिटेबल ट्रस्ट इत्यस्यापि न्यासी अस्ति। मंगलौरनगरे काशीमठस्य केन्द्रस्थानं देहली कार्यालयः च वर्तते। महोदयः सोनीवर्यस्य स्वागतं व्याहरति। इतः परं वयं मान्यस्य सुरेश सोनीवर्यस्य मार्गदर्शनं प्राप्स्यामः। अहं श्रीमन्तं सोनीवर्यम् अनुरुन्धे यत् सः अस्माकं मार्गदर्शनं कुर्यात्। वैयक्तिकगीतानन्तरम् अस्माकं मार्गदर्शनं कुर्यात्। इदानीं वैयक्तिकं गीतं गातुम् आगच्छति डॉक्टर दादूभाई त्रिपाठी, छत्तीसगढ़ प्रान्तमन्त्री। राष्ट्रसंघटकं सुजनवन्दनीयं हिन्दुराष्ट्रसंघटकं सुजनवन्दनीयं
केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं राष्ट्रमिदं हिन्दूनां खलु सनातनं राष्ट्रमिदं हिन्दूनां खलु सनातनं विघटनया जातं चिरदास्यभाजनं विघटनया जातं चिरदास्यभाजनं दुःखदैन्यपीडितमिति पीडितहृदयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं भगवध्वज एव राष्ट्र गुरुरयं महान् भगवध्वज एव राष्ट्र गुरुरयं महान् देशोऽयं खलु देवो जगति महीयान् देशोऽयं खलु देवो जगति महीयान् बोधयन्तमिति तत्त्वं बोधयन्तमिति तत्त्वं सतत स्मरणीयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं वीरव्रतमेव परं धर्मनिधानं वीरव्रतमेव परं धर्मनिधानं सुशीलमेव लोकेऽस्मिन् परमनिधानं सुशीलमेव लोकेऽस्मिन् परमनिधानम् उपदिशन्तमिति सारम् उपदिशन्तमिति सारं दृढमाचरणीयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं नेतुं निजराष्ट्रमिदं परमवैभवं नेतुं निजराष्ट्रमिदं परमवैभवं नयत विलयमन्तर्गत सकलभेदभावं नयत विलयमन्तर्गत सकलभेदभावं संघमन्त्रमिति जपन्तु संघमन्त्रमिति जपन्तु मेकमे शृणीयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं हिन्दुराष्ट्रसङ्घटकं सुजनवन्दनीयं हिन्दुराष्ट्रसङ्घटकं सुजनवन्दनीयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं केशवं स्मरामि सदा परमपूजनीयं। संस्कृत भारती के अखिल भारतीय अध्यक्ष आदरणीय गोपबंधु मिश्र जी,
संस्कृत भारती के अन्य पदाधिकारी, और अपनी इस राष्ट्रीय बैठक में आए हुए देश भर से संस्कृत और उसके द्वारा संस्कृति और उसके द्वारा देश के समाज और देश के जीवन को समुन्नत करने के कार्य में लगे हुए सभी आत्मीय कार्यकर्ता बहनों तथा भाइयों, स्वामी विवेकानंद कहते थे कि इस विश्व में प्रत्येक व्यक्ति आता है तो भगवान उसको कोई ना कोई मिशन देकर भेजता है। जैसे व्यक्ति का रहता है वैसे ही राष्ट्रों का भी रहता है। प्रकृति में कोई भी अस्तित्व जो है उसका कुछ न कुछ हेतु है, निर्हेतु कुछ नहीं है। महर्षि चरक ने चरक संहिता लिखी तो वो कहते हैं कि प्रत्येक जो औषधि है, प्रत्येक जो तत्व है, उसकी 5 अवस्थाएं हैं। एक स्थूल है जो हम देखते हैं, एक स्वरूप है जो ढांचा बनता है, फिर एक उसका सूक्ष्म अस्तित्व है जिसको हम एटॉमिक स्ट्रक्चर कह सकते हैं। फिर ये स्ट्रक्चर भी जिससे बनता है वो एक विशिष्ट, जिसको सांख्य शास्त्र त्रिगुण कहता है, तो वो कहते हैं कि अव्यय है। और अंत में वो कहते हैं कि अर्थत्व। कोई भी रचना है, कोई भी क्रिया, हर एक का कुछ न कुछ अर्थ है, कुछ न कुछ अर्थत्व है, कुछ न कुछ मिशन है। तो युगों से भारत का भी एक मिशन है, भारत का भी कोई एक उद्देश्य है। संघ के द्वितीय सरसंघ चालक श्री गुरु जी कहते थे कि युगों से मानव जाति का एक स्वप्न है कि मानव की एकता हो, विश्व में शांति हो, विश्व का कल्याण हो। अलग अलग कालखंडों के अंदर, संपूर्ण विश्व के अंदर मानव जाति का ये सपना सतत मानव की एकता, विश्व की शांति और विश्व का कल्याण। तो गुरु जी कहते थे ये जो युगों से मानव जाति का स्वप्न है, इसको अगर प्राप्त करना है तो उसकी पहली शर्त है हिंदू संगठन। और जब वो ये कहते थे तो उसका भाव था कि हिंदू समाज का जो एक जीवनादर्श है, जिन जीवन मूल्यों के लिए, जिन आदर्शों के लिए ये देश, ये समाज अस्तित्व में है, वो अगर प्रबल बनता है तो विश्व की ये जो कामना है, मानव की एकता, विश्व की शांति और विश्व का कल्याण, उसकी प्राप्ति की दिशा में कुछ आगे बढ़ सकते हैं। क्योंकि यही एक देश रहा है कि जिसने मौलिक रूप से एक अधिष्ठान माना कि एक ही तत्व सर्वत्र व्याप्त है और एक ही तत्व अनेक हुआ है। इसलिए जो डाइवर्सिटी है, विविधता है, वो भिन्न भिन्न नहीं है, भेद नहीं है, वो एक की विविध अभिव्यक्तियां हैं। और जब ये अलग अलग होते हुए भी हम एक के ही अंश हैं, यह जब भाव रहता है तो बाह्य विविधताएं आपसी संघर्षों का कारण नहीं बनती है।
आज विश्व के अंदर हम एथेनिक संघर्ष देखते हैं, भाषाओं को लेकर संघर्ष देखते हैं, देश के अंदर भी देखते हैं, समाजों के समूह के अंदर भी देखते हैं। उसका ये कारण है कि जब हम अपने को अलग अलग समझते हैं तो कोई ऊंचा समझता, कोई नीचा समझता है। और ये जो मौलिक तत्व ज्ञान वो इसी देश के पास है, और विश्व को अगर अस्तित्व रहना है तो इस तत्व ज्ञान की आवश्यकता पड़ेगी। और इसीलिए हम देखते हैं कि दुनिया में अनेकों सभ्यताएं आईं और चली गईं, इतिहास के अंदर खो गई। अनेकों सभ्यताएं इतिहास की पुस्तकों में या म्यूजियम के अंदर हम देख पाते हैं, लेकिन भारत की संस्कृति सनातन काल से सतत प्रवाहित है, क्योंकि इस विश्व के अस्तित्व के लिए इसकी आवश्यकता है। लेकिन काल के प्रवाह में होता है, उतार और चढ़ाव आते हैं। हमारे यहाँ युग की कल्पनाएं करते हैं ना, चतुर्युग की, तो उसकी अनेक व्याख्याएं। उसमें एक ये व्याख्या है कि हर युग के अंदर धर्म की जो अभिव्यक्ति है समाज के अंदर, उसका एक स्तर रहता है, और इसलिए धर्म की अभिव्यक्ति के आधार पर युगों का विभाजन खगोलीय या काली गणना से नहीं, ये भी एक दृष्टि अपनी आ रही है। और इसलिए पौराणिक काल से हम देखते हैं कि सतयुग, त्रेता, द्वापर, कलयुग की व्याख्या करते समय कहते हैं कि सतयुग क्या है, जब समाज धर्म के चारों पैर पर खड़ा है। हर व्यक्ति के अंदर, परिवार के अंदर, समाज के अंदर जीवन के जो श्रेष्ठतम मूल्य वो समाज जीवन के व्यवहार में है। और ऐसा रहता है, इसीलिए हमारे पूर्वज दुनिया के लोगों के सामने घोषणा उन्होंने की, एतद्देश प्रसूतस्य सकाशाद अग्र जन्मना स्वम स्वम चरित्रम शिक्षैरन पृथिव्याम सर्वमानवा, कि यहाँ का एक आइडियल आदर्श समाज है। पर समय पर हमें पतन आता है, तो धर्म थोड़ा नीचे होता है, तो त्रेता में 3 पैर पे रह जाता है, द्वापर में 2 पैर रह जाता है, आजकल कलयुग चल रहा है तो 1 ही पैर पर है। और इसलिए विधाता ने भारत का लक्ष्य तो निर्धारित कर रखा है, हिंदू समाज का लक्ष्य निर्धारित कर रखा है, लेकिन हिंदू समाज, भारत का अपना समाज, उस लक्ष्य के अनुकूल समाज की क्या स्थिति है। तो ये समाज धीरे धीरे अगर चारों पैरों पर खड़ा होता है तो इसी समय में सतयुग आ जाएगा, उसके लिए कोई राह देखने की जरूरत नहीं है। और इसलिए समाज परिवर्तन एक बड़ा काम है। इस व्यक्ति के अंदर परिवर्तन, समाज के अंदर परिवर्तन, जिसको अनेकों महापुरुषों ने कहा, स्वामी विवेकानंद ने कहा कि मैन मेकिंग एंड कैरेक्टर बिल्डिंग। और ये कैसे करना, तो उन्होंने कहा बी एंड मेक, स्वयं बने, दूसरों को बनाएं। तो इसे प्राप्त करने के लिए, और लगभग 100 वर्ष पूर्व इस देश के अंदर राष्ट्रीय स्वयंसेवक संघ के रूप में एक धारा प्रारंभ हुई, और उसी एक मूल विचार की प्रेरणा को लेकर समाज जीवन के सभी क्षेत्रों में अनेकों संस्थाएं, अनेकों लोग कार्य कर रहे हैं। उसको भी 100 साल होने वाले हैं, और देश के वातावरण में भी कुछ समस्याएं भी दिख रही हैं, वहीं एक आशा की किरण के नाते समाज में देश अपने उचित स्थान को विश्व के रंगमंच पे प्राप्त करे, उस दिशा में चेष्टाएं भी चल रही है। भारत का विश्व के अंदर एक स्थान भी बढ़ रहा है, देखने की दृष्टि भी लोगों की बदल रही है, और जो भिन्न भिन्न प्रकार के संकट विश्व झेल रहा है, तो उसकी दृष्टि से भी कहीं ना कहीं एक दिशा, कहीं ना कहीं एक प्रेरणा उस नाते भी भारत की ओर देख रहे हैं। और देश में एक चर्चा का भी विषय है
कि अभी अभी कुछ समय पहले 75 वर्ष स्वाधीनता के वर्तमान समय के अंदर देश भर में एक जागरण हुआ और एक लक्ष्य की चर्चा देश भर में है कि जब 100 साल पूरे होंगे तो आने वाले 2047 तक भारत हर दृष्टि से, आर्थिक दृष्टि से, सैनिक दृष्टि से, विद्वत्ता की दृष्टि से और सर्वोपरि जिसके लिए भारत प्रसिद्ध है, उन सभी दृष्टियों से देश खड़ा हो। इस नाते से आने वाले समय के अंदर देश के अंदर हर व्यक्ति को, हर संगठन को, हर संस्था को अपना अपना कार्य करते हुए कुछ मूलभूत बातों की ओर सभी को ध्यान देने की जरूरत है। और इसी दृष्टि से एक आह्वान आने वाली संघ की शताब्दी के निमित्त भी और फिर आने वाले आगे के एक 20-25 वर्षों तक एक संपूर्ण समाज के अंदर एक परिवर्तन लाना है, तो उसके लिए कुछ एक लक्ष्य, कुछ एक दिशा और किन किन क्षेत्रों में करना है, इसकी एक चिंतन हुआ है। आप सब संस्कृत क्षेत्र के हैं, इसलिए चीज़ों को सब जानते हैं, तो बहुत व्याख्या करने की ज़रूरत नहीं है, लेकिन संकेत रूप में उन कुछ बातों को मैं आपके सामने रखता हूँ। जब परिवर्तन लाना रहता है तो अभी हम जहाँ हैं और जिस दिशा में परिवर्तन करना है, तो एक संपूर्ण राष्ट्र के सामने, देश के सामने एक पंच परिवर्तन इस रूप में विषय प्रस्तुत किया जा रहा है। उसमें से कुछ की तो अपने संगठन के अंदर पहले भी अपने अखिल भारतीय बैठकों में चर्चा हुई है। वो पंच परिवर्तन के विषय हैं, तो उसमें सर्वाधिक मूल और सबसे जो पहला है वो परिवार प्रबोधन, दूसरा सामाजिक धरातल के ऊपर है सामाजिक समरसता, तीसरा व्यक्ति समाज का प्रकृति के साथ में जो संबंध है वो पुनर्जीवित करना, पुनर्परिभाषित करना, पुनः अपनी जीवन शैली के अंदर लाना, इसलिए पर्यावरण। और देश को अगर विश्व को कुछ दिशा देनी तो अपने स्व के आधार पर खड़ा होना होगा, इसलिए जीवन में स्वदेशी जीवन शैली और सर्वोपरि एक राष्ट्र के नाते, एक राष्ट्र के नागरिक के नाते जो एक नागरिक बोध, नागरिक शिष्टाचार, नागरिक कर्तव्य जो है, उस दृष्टि से समाज ने सिद्ध होना। ये 5 दिशाओं के अंदर समाज आगे गतिमान होता है, तो जो विश्व को मार्गदर्शन करने वाला देश या समाज उस दिशा के अंदर आगे बढ़ेंगे। और इस नाते से इस पंच परिवर्तन की जो धारा है, इसको वेग देने की आवश्यकता है। परिवार प्रबोधन बहुत मूल है, क्योंकि इस समय हम देखते हैं कि पश्चिमी और भारतीय सभ्यता के इस संघर्ष के अंदर जो प्रभाव उत्पन्न हो रहा है, उसमें धीरे धीरे दुनिया की कितनी ताकतें आई और गईं, लेकिन जो परिवार इंस्टीट्यूशन थी, परिवार संस्था थी, वो अखंड रही अपनी। अब उस मूल पर ही आघात, और इसलिए टूटते हुए परिवार और उसके फिर संपूर्ण समाज पर दुष्परिणाम। तो इस नाते से यह प्रत्येक परिवार के अंदर जो है पारिवारिकता, पारिवारिक बोध, इसका एक अपने यहाँ पर एक दीर्घ परंपरा रही है, उसको पुनर्जीवित करने की जरूरत है। क्योंकि पश्चिमी सभ्यता, आज अनेकों विचारक कहते हैं कि पश्चिम की सभ्यता अस्ताचलगामी सभ्यता हो रही है।
आज थोड़े बहुत संपन्न देख रहे होंगे, लेकिन वर्तमान समय में यूरोप जो है, आश्चर्य न करें कि अगले 10-15 साल के अंदर बैठ जाए। अमेरिका जैसे देश के अंदर भी, और टेस्ला का मालिक कहता है कि ऐसी स्थिति ना आ जाए कि अमेरिका बैंक करप्ट हो जाए। क्यों? समाज के स्तर पर समाज समाप्त हो गया। 60-70% सिंगल पेरेंट फैमिली रहेंगी, नई जनरेशन आ नहीं रही है, तो धीरे धीरे समाज मृत्यु की ओर बढ़ने लगता है। समाज समाज के नाते नहीं रहता है। तो अपने यहाँ पर उसका मूल कारण रहा कि पश्चिम के अंदर जो वर्तमान सभ्यता बनी, उसका बिल्डिंग ब्लॉक, कोई मकान बनता है तो उसकी एक आधारभूत इकाई रहती है, वो इंडिविजुअल हो गया, व्यक्ति। इसलिए पूरे पश्चिमी सिस्टम के अंदर व्यक्ति की प्राइवेसी, व्यक्ति के अधिकार सुप्रीम हो गए। वो अगर है तो फिर बाकी इकाइयाँ हैं, वो अगर नहीं है तो फिर बाकी इकाई से कोई मतलब नहीं। इसलिए डाइवोर्स हो जाता है, परिवार टूट जाते हैं। धीरे धीरे स्वच्छंदतावादी आंदोलन चलने लगते हैं। प्रारंभ कालतः वेदेषु प्रारंभ कालतः एतादृशी दृष्टिः निहिता अस्ति। किंतु परंतु अर्थात सर्वथा एतेषु प्रसंगेषु मानवीयवृत्तयः, मानवीयप्रसंगाः, प्रापंचिकविषयाः, पाञ्चभौतिकविषयाः एते सर्वे भवन्ति विविधेषु प्रसंगेषु। तेषु प्रसंगेषु अस्माभिः किं करणीयं? धैर्येण, पुनः लक्ष्यसिद्धये कुण्ठाराहित्यं भवतु चित्तं, रागरहितं जीवनं भवतु, द्वेषरहितं जीवनं भवतु, ईश्वरः सर्वं पश्यति, एतादृशः बोधः सर्वथा मनसि भवतु। सर्वं पश्यति, ईश्वरः सर्वभूतानां हृदये अर्जुन तिष्ठति। अर्थात सर्वथा विद्यमानः ईश्वरः मम एकं क्षणं, एकां दृष्टिं, एकं चिन्तनं, एकं भावं पश्यति, प्रेरयति, सर्वं निर्दिशति इति तादृशः भावः ऐश्वर्यः भावः भवति। यत्किमपि क्रियमाणमस्ति तत् ऐश्वर्यं कार्यम्, ऐश्वरं कार्यमस्ति, दैवं कार्यमस्ति, दैवदत्तः एषः अवसरः, देवेन प्रदत्तः एषः अवसरः इति मत्वा वयं कार्यं कुर्मः चेत् इतरे विषयाः, प्रापञ्चिकाः विषयाः आगच्छन्ति, गच्छन्ति, आगम अपायवृत्तयः भवन्ति। ते अस्मान् तथा प्रभावयितुं न शक्ष्यन्ति यथा प्रभावयन्ति सामान्यतः। क्षणे तुष्टिः, क्षणे दृष्टिः, एतादृशभावः जीवने न आयास्यति, ईश्वरस्य अनुग्रहः प्राप्स्यते। अस्मिन् अवसरे सर्वेषां कृते मादृशः जनः भवत्सु एकः कश्चित् एतस्मिन् अवसरे सर्वेषु हृदयेषु विद्यमानं भगवन्तं एषः जनः प्रार्थयते इति तादृशः दैवदत्तेषु अवसरेषु, दैवदत्ते कार्ये प्रवृत्तये, लक्ष्यसिद्धये जीवनं वैकुण्ठमयं भवतु, कुण्ठारहितं भवतु, एतत् चित्तं वैकुण्ठं भवतु, एतत् कार्यं वैकुण्ठमय यात्रा कारणेन भवतु इति उद्दिश्य यत् कार्यं संस्कृतभारत्याः संकल्पितं शुद्धसंकल्पेन प्रारब्धं कार्यमस्ति, शुद्धसंकल्पः अस्ति चेत् तस्य पूर्तये अपि तादृशं धैर्यं, तादृशी दृष्टिं, तादृशं भावं, तादृशं चिन्तनं सर्वथा ईश्वरः मनसि दद्यात्। सर्वेषामपि अन्तःकरणे विद्यमानः ईश्वरः सर्वेषां कृते अपि तादृशं भावं सर्वथा अनुग्रहपूर्वकं दद्यात्। एतदेव उक्त्वा भवतां कृते पुनः शिवास्ते पन्थानः सन्तु इति इतः परम् अस्माभिः प्राप्तव्यमस्ति। सर्वेषां कृते शुभाशयान् विज्ञाप्य विरमामि। जयतु संस्कृतं, जयतु भारतम्। हिमगिरेः शृङ्गं देवनदीं गङ्गा मनसि निधाय हि अनुभवामः अनुपममुत्तुङ्गं भावम् अनुपममुत्तुङ्गम् दिव्यसनातनसंस्कृतिः यतो हि वेदपुराणानि हिन्दोरुन्नतविश्वकोशः
नत्यवनत्योः सदृशानि गिरिशिखराणि भीरुमनस्वपि धीरस्वभावं जनयेयुर्हिमभवनानि हिमगिरेः शृङ्गं देवनदीं गङ्गां मनसि निधाय हि अनुभवामः अनुपममुत्तुङ्गं भावम् अनुपममुत्तुङ्गम् तं सुरलोकमतिक्रम्य अवतीर्णाया भागीरथी भारतमातुः संगेन पुण्या जाता भाग्यवती हिन्दुदेशे प्रतिजनमनसः पावनकारिणि पुण्यवती हिमगिरेः शृङ्गं देवनदीं गङ्गां पराजयोऽपि सोपानं धैर्यं विजयस्य निदानं गच्छतु दुःखितबन्धुभ्यो वक्तुं धैर्यसमाधानं मातुः गौरवपरिरक्षायै मातुः गौरवपरिरक्षायै निष्ठं तनुहृद्धनप्राणं निष्ठं तनुहृद्धनप्राणं हिमगिरेः शृङ्गं देवनदीं गङ्गां मनसि निधाय हि अनुभवामः अनुपममुत्तुङ्गं भावम् अनुपममुत्तुङ्गम् अनुपममुत्तुङ्गम् निस्पन्दात्मनन्दिताखिलजगत्कन्दामनन्दप्रभां भाषुतभावमरन्दचन्दनरसप्रस्यन्दनिस्यन्दनीं स्वच्छन्दामुद्मोदमे दुर्मदामानन्दमन्दाकिनीं तां वृन्दारकवन्दवन्दितपदां वन्दामहे मातरं। पराम्बा भारत माता अखिल भारतीय गोष्ठ्याम् आगताः मान्याः सुरेश सोनी महोदयाः अखिल भारतीय अध्यक्षाः महामन्त्रिणः सहकारी आत्मीय भव्य भारतस्य निर्मातारः कार्यकर्तारः बान्धवाः भ्रातरः भगिन्यश्च सूचनायाः पालनं प्रमुख कार्यम् अस्माकं। प्रप्रथमं तु सर्वेषां कृते ओणं वामन जयन्ती अवसरस्य अन्यच्च गणेशोत्सवस्य सर्वेभ्यः शुभकामनाः शुभाशयाः। यदा सूचना लब्धा समापन सत्रे मया किमपि वक्तव्यम् अस्ति, पुनः इतः सञ्चालनेन उक्तम् उद्बोधनम् अध्यक्षमहोदयेन उक्तं पाथेयं तद् दातुं मम सामर्थ्यं नास्ति, जीवने अपि अहं दातुं न शक्नोमि। पाथेयं तु पाथेयं दानस्य अधिकारः अध्यक्षस्य, प्रप्रथमं तु सङ्घटनमन्त्रिणः नास्ति इति मम निवेदनम्। अहं केवलं मम मनसि यत् किमपि अस्ति सहकारी इति वाक्यं यद् उक्तम् अस्मिन् विषये काचित् चर्चा, पुनः वयम् अत्र गोष्ठीनिमित्तम् आगतवन्तः, तु गोष्ठ्यां ये विषयाः चर्चिताः प्रायः पुनः स्मारणं मध्ये मध्ये वयं कुर्मः। तो इतः गत्वा अस्माभिः किं करणीयं कथं करणीयं तत्तु उत्तममेव।
न्यास मंदिरस्य पवित्रे परिसरे परम पूज्यानां श्रीमतां सुतेन्द्र तीर्थ स्वामीपादानां जन्मशताब्दी वर्षे स्वामीपादानाम् अनुग्रहं वयं प्राप्तवन्तः। वर्तमान काशी मठाधीशाः स्वामी संयम तीर्थ स्वामिनः तेषां चतुर्मासः मुम्बै नगरे अधुना प्रचलति। ते मुम्बै नगरे सन्ति। तेषाम् आशीर्वादः संस्कृतभारती निमित्तं संस्कृतभारती कार्याय सर्वदा अस्ति भविष्यति अपि इति अस्माकम् आशा। यत्किमपि अत्र प्रचलति ते ततः पश्यन्ति। अत्र यत्किमपि एते निर्माणं कुर्वन्ति साक्षात् ते पश्यन्ति। यथा ह्यः विभिन्नेषु स्तरेषु अस्माकम् उपवेशनं समूहेषु क्षेत्रगोष्ठ्याः तु कुत्र कुत्र सम्पूर्ण मठे संस्कृतमय वातावरणम् अस्ति तथा ते ततः पश्यन्ति। तेषां ततः आशीर्वादोपि अस्माभिः प्राप्ताः सूचना अपि लब्धा कि सर्वदा संस्कृतभारती कार्याय स्वामीपादानाम् आशीर्वादः अस्ति इति। अपरः निवेदनं संगठनस्य सर्वविधः विकासः अस्माकं मूलकार्यं। वयं सर्वेपि प्रमुखकार्यकर्तारः। संगठनं नाम शरीरं। यथा शरीरे मेरुदण्डः तथैव संगठनस्य वयं सर्वेपि मेरुदण्डः। मेरुदण्डवत् तदर्थम् अस्माकं सर्वविध यथा वयं वदामः सर्वस्पर्शी सर्वव्यापी। एतस्य विषये कारणं किम्? अन्यस्मिन् संगठने वदन्ति चेत् भिन्नं, किन्तु संस्कृते यदि वदन्ति तो तस्य प्रत्यक्षं दर्शनं भवेत्। कारणम् एतादृशं विमर्शं समाजे आरम्भात् निर्मितम् आसीत्, नेरेटिव् निर्मितम् आसीत् कि संस्कृतम् एक वर्गविशेषं स्थान विशेषम एवं सर्वं निहितम् आसीत्। तो संस्कृतस्य यदि नाम आगच्छति समाजे तो जनानां चिन्तनं दृष्टि आध्यात्म धार्मिकं मन्दिरं मठ एतेषु स्थानेषु अटति। एतद् वयं कथं दूरं कर्तुं शक्नुमः? दूरं नाम सर्वव्यापी सर्वस्पर्शी। तो व्यापी विषये यदि चर्चां कुर्मः तो अस्माकं भौगोलिकी रचना और भौगोलिक रचना विषये तो भाग्यम अस्माकं कि यत्किमपि कार्यं कर्तुं व्याजम् अनिवार्यं, बहाना अनिवार्यं। व्याजं नाम किमपि तु व्याजं किं लब्धम्? इदानीं 2025 आगच्छति, संघस्य शताब्दीवर्षः। एतद् आचरणीयं सूचना नास्ति, किन्तु अस्माकं भारते वा अन्यत्र सनातनविषये यत्किमपि वयं चिन्तनं कुर्मः तो तस्य संरक्षणार्थं यत् संगठनानि कार्यं कुर्वन्ति तेषां विषये संघः प्रमुखं। तस्य शताब्दीवर्षं यदि अस्ति तेन व्याजेन अस्माकं कार्यमपि वर्धितं भवतु। तदर्थं सर्वव्यापी तो वयं लक्ष्यं स्वीकृतवन्तः 100% कार्यं जनपदेषु भवेत् इति अस्माकं लक्ष्यमस्ति। तो यदि केन्द्रतः 100% लक्ष्यं स्वीकृतवन्तः तो वयं प्रति प्रान्तं तद् लक्ष्यपूर्तिनिमित्तम् अध्यक्षमहोदयेन पूर्वं लक्ष्यस्य विषये यत् सङ्केतं कारितं तदेव लक्ष्यं मूलं कि अस्माकं मूलबिन्दुः तदस्ति कि वयं प्रतिजनपदं प्राप्तुं शक्नुमः। द्वितीयं विकासखण्ड तो 50% विकासखण्डेषु अस्माकं कार्यं भवेत्। तो एकेन प्रयत्नेन एकेन करणेन किमपि न भवति। अस्माकं अखिल भारतीय उपाध्यक्ष पूर्वमेव उक्तवान् अस्ति 123 वा 101, 2, 3 किं तदर्थं मिलित्वा यदि वयं किमपि चिन्तयामः तो वयं तद् लक्ष्यं पूर्णं कर्तुं शक्नुमः। उदाहरणमपि अस्ति अस्माकं पुरतः। यत्र किञ्चित् विपरीत परिस्थितिः अस्ति मणिपुरं
पंजाब जम्मू काश्मीरम तत्र वयं पश्यामः ततः अपि कार्यकर्तारः अत्र आगताः उत्सव अवसरे अपि आगताः ओणम् अस्ति केरले महाराष्ट्रे सम्पूर्णं गणेशोत्सवस्य महान् कार्यक्रमाः भवन्ति तथापि वयम् अत्र आगतवन्तः इत्युक्ते अस्माकं ध्येयवादः अस्माकं निष्ठा अस्माकं समर्पणम् अत्र अस्ति सङ्घटने तु वयं सर्वेपि कार्यकर्तारः केपि अवकाशं स्वीकृत्य आगतवन्तः विरामं स्वीकृत्य आगतवन्तः यदि विरामं न आसीत् येन केन प्रकारेण गोष्ठ्यां मम उपस्थितिर्भवतु वयम् इति धिया अत्र प्राप्तवन्तः मूलकार्यं लक्ष्यं कि अस्माकं कार्यविस्तारविषये चर्चा आसीत् तो कार्यविस्तारस्य चर्चा तु कथं कर्तुं शक्नुमः और सर्वव्यापी तो सर्वव्यापी सर्वस्पर्शी विषये चिन्तनं कुर्मः तो अस्माकं जनपदगणे विभागगणे प्रान्तगणे क्षेत्रगणे जनाः तादृशाः सन्ति वा उत वयं वक्तुं शक्नुमः सर्वस्पर्शी अस्ति भौगोलिकरचनायाम् अस्माकं दृष्टिः गच्छति चेत् व्यापी वयं चिन्तनं कर्तुं शक्नुमः सर्वस्पर्शी तो अस्माकं कार्यम् अत्र वाक्यं वयं पश्यामः अस्यां गोष्ठ्यां सर्वत्र पत्रकेषु फलकेषु सर्वत्र एकं वाक्यं लिखितं भवति संस्कृतं सर्वत्र संस्कृतं सर्वेषां तो संस्कृतं सर्वत्र संस्कृतं सर्वेषाम् एतदर्थमेव कि सर्वस्पर्शी भवतु द्वितीयं संख्याविषये कार्यक्रमेषु अध्ययनं चर्चा आसीत् उत्तममेव लक्ष्यमपि स्वीकृतवन्तः सम्यक् गणना अपि अस्ति मम प्रान्ते 300 कार्यकर्तारः 500 कार्यकर्तारः 800 कार्यकर्तारः एकवर्षाभ्यन्तरे लक्ष्यं स्वीकृत्य एतस्मिन् विषये उपवेशनं योजना रचना क्रियान्वयनम् अत्रापि अस्माकं दृष्टिः यदि भवति सर्वेषां तर्हि बहु उत्तमम् उदाहरणार्थं संख्यात्मकविषये तु वयं चिन्तनं कुर्मः किन्तु गुणात्मकं तो गुणवृद्धिविकासः यदि अस्ति कार्यकर्तॄणां गुणवत्तावर्धनविषये गुणवृद्धिविषये अस्मिन् विषये अपि किञ्चित् अस्माकं यदि सर्वेषां प्रमुखकार्यकर्तॄणां यदि दृष्टिः आगच्छति तर्हि मम निवेदनं तो संख्यात्मिका वृद्धिः केवलं न गुणात्मिका वृद्धिः अपि अपेक्षिता द्वितीयं भाषा अस्माकं साधनं साध्यं तु भिन्नम् अस्ति संस्कृतेन का सेवाकार्यमेव अस्ति संस्कृतभारत्याः केचन भिन्नमार्गेण सेवाकार्यं कुर्वन्ति केचन शिक्षामाध्यमेन कुर्वन्ति केचन भाषामाध्यमेन कुर्वन्ति वयं सङ्कल्पं स्वीकृतवन्तः भाषामाध्यमेन कुर्मः तो यदि भाषामाध्यमेन करणीया तेषु अहमपि अस्मि ममपि भाषा शुद्धा नास्ति तो वयं मिलित्वा भाषाविषये अपि आग्रहः यदि अस्माकं भवति पुनः भिन्न भिन्न वयं कार्यविस्तारविषये कार्यदृढीकरणविषये चर्चां यदि कुर्मः तद्विषये तु अस्माकं ये आयामाः सन्ति कार्यविभागाः सन्ति एतेषां कार्यविभागानाम् आयामानां कार्यं मम स्थाने अस्ति वा व्यवस्थितं प्रचलति वा तस्य गणरचना कृता अस्ति वा अत्रापि किञ्चित् वयम् अवलोकनं कुर्मः अवलोकनं मध्ये मध्ये केचन प्रमुखकार्यकर्तारः उपविशन्ति समीक्षणमपि चलति वर्षे एकवारं समीक्षणं करणीयमिति नास्ति तु तदर्थं वयं वदामः अवलोकनं तु पृष्ठे अपि द्रष्टुं शक्नुमः सिंहावलोकनं भविष्ये किं भवितुमर्हति लक्ष्यं यथा उक्तमस्ति तो लक्ष्यनिमित्तं यावलोकनम् अस्ति तद् द्रष्टुं शक्नुमः सूक्ष्मावलोकनं कर्तुं शक्नुमः आत्मावलोकनं कर्तुं शक्नुमः कि मम यद् उत्तरदायित्वम् अस्ति अस्मिन् विषये मया किमपि साधितं वा न साधितं वा तो कार्यविस्तारविषये पूर्वं चर्चा आसीत् तो कार्यविस्तारविषये कथं भविष्यति तो सर्वेषां कार्यकर्तॄणां प्रवासः अपेक्षितः प्रवासी कार्यकर्तारः यदि वयं विस्तारकपूर्णकालिकाः मिलन्ति तो वयं वक्तुं शक्नुमः भवन्तः
पंचविंशतिदिनानां प्रवासं कुर्वन्तु, 28 दिनानां प्रवासं कुर्वन्तु, किन्तु गृहस्थकार्यकर्तॄणां काचित् मर्यादा भवति। आग्रहं कुर्मः यदि मासे विरामदिनानि 4 भवन्ति तु वयं दिनत्रयं व दिनद्वयं मासस्य प्रथम रविवासरः कुटुम्बकार्यार्थं, मासस्य द्वितीय रविवासरः समाज कार्यार्थं, संस्कृत कार्यार्थम एवमपि यदि किंचित कुर्मः तो अस्माकं संपूर्ण प्रांत कार्यकारिण्यां 21 पदानि सन्ति और यदि 20 जनाः मासे दिनद्वयं प्रवासं कुर्वन्ति तो अस्माकं हस्ते 40 प्रवासाः भवन्ति। एक पूर्णकालिकस्य न अपि च पूर्णकालिकद्वयस्य प्रवासं वयं पूरयितुं शक्नुमः। अस्मिन् विषये कार्यविस्तारविषये किञ्चित् वयं विचारं कर्तुं शक्नुमः। ज्येष्ठानां प्रवासः, ज्येष्ठकार्यकर्तॄणां प्रवासः यदि भवति, सामान्यरूपेण केचन वदन्ति अधिकारिणः न ज्येष्ठकार्यकर्तारः वयं परस्परं तथा भवति न दायित्वानुसारं गणना क्रियते। यदि दायित्वमस्ति तदनुसारं तेषां प्रवास यदि भवति तो प्रवास योजना व्यवस्थितम् अस्माकं प्रान्तस्यपि क्षेत्रस्यपि अखिल भारतीयस्तरस्यपि प्रवासी कार्यकर्तॄणां प्रान्त अन्यच्च प्रवास कार्यकर्तॄणां यदि योजना व्यवस्थिता भवति अनन्तरम् अनुवर्तनं च एतेन कार्यविस्तारः सम्यक् भवितुमर्हति। कारणं किं, कः कुत्र गन्तुं शक्नोति। यदि यत्र कार्यं व्यवस्थितमस्ति, रचना व्यवस्थिता अस्ति, सम्यक् गणरचना अस्ति, समितिः अस्ति, सर्वमस्ति, नित्यनैमित्तिकं कार्यमपि प्रचलन्ति, तत्र तु सर्वेपि गन्तुं शक्नुवन्ति। किन्तु यत्र नास्ति कार्यं तदा एव सर्वव्यापी भौगोलिकरचना, तो अस्माकं प्रान्तस्य पूर्णसर्वेक्षणं नाम वयं विकासखण्ड विषये वृत्तं वदामः, जनपदानां विषये वृत्तं वदामः, ग्रामविषये वयम् एतावत् अस्माकम् अध्ययनं भवेत् कि अस्माकं जनपदे आहत्य कति ग्रामाः सन्ति, ग्रामाणामपि गणना अस्माकं रचनायां यदि भवति तो अस्माकं जनपदे कति ग्रामाः सन्ति, कति ग्राम पंचायत सन्ति, कति विकासखण्डाः सन्ति, पुनः वयं स्वकीय अवलोकनं कर्तुं शक्नुमः कि अहं कुत्र पर्यन्तम् अस्मि। अस्मिन् विषये अपि किञ्चित् वयं सर्वे मिलित्वा विचारयामः। अग्रिमस्ति दृढीकरणं। तु दृढीकरणस्य विस्तारमाध्यमेन वयं तत्र गन्तुं शक्नुमः, अन्वेषणं कुर्मः, किन्तु दृढीकरणनिमित्तं गोष्ठी, अभ्यासवर्गः, नैपुण्यवर्गः, भाषावर्गः, प्रशिक्षणवर्गः, विभिन्नवर्गाः वयं सञ्चालनं कर्तुं शक्नुमः। एतदेव दृढीकरणं नाम नित्यकार्यं किमपि वयं दर्शितुं शक्नुमः। संस्कृतभारत्या एतत् चलति, गोष्ठी नियमित भवति, मासिक उपवेशनं भवति, यथा अस्माकं रचना अस्ति। अखिल भारतीय स्तरे वारद्वयम् उपविशामः वयम्। एकं तु अखिल भारतीय गोष्ठी, द्वितीया भवति समीक्षा योजना गोष्ठी। तथैव क्षेत्रस्तरे अपि वयं न्यूनातिन्यूनं 3 वारम् उपविशामः। तो 3 वारं कथम् उपवेष्टुं शक्यते, तो एकं तु अत्र क्षेत्रगोष्ठी जाता अस्ति, एकं समीक्षा समये अपि क्षेत्रगोष्ठी भवति, और तृतीयं स्वक्षेत्रे न्यूनातिन्यूनं क्षेत्रे इकाई यदस्ति, क्षेत्रघटकाः ये सन्ति, ते तत् स्वक्षेत्रे यदि एकवारम् उपविशन्ति तो क्षेत्रे वारत्रयम् उपविशामः। एवमेव प्रान्तस्य वारचतुष्टयं वयम् उपवेष्टुं शक्नुमः। मासचतुष्टये एकवारं, वो मासत्रये एकवारं। यत्र किञ्चित् मासचतुष्टये मासत्रयस्य एवम् अस्ति, किञ्चित् पर्वतीय क्षेत्रे मैदानी क्षेत्र मध्ये किञ्चित् भेदः अस्ति, तो तत्र भौगोलिकरचना अध्ययनं कृत्वा कर्तुं शक्नुमः। तो तत्र वारचतुष्टयम् उपविशामः। तथैव मासद्वये एकवारं विभागस्य गोष्ठीविषये अस्माकम् आग्रहः भवेत्। सङ्घटनदृढीकरणार्थं गोष्ठीवर्गः अपेक्षितः, तो विभागस्य मासद्वये एकवारम् उपविशामः। पुनः अग्रिम घटकः अस्माकं जनपदमस्ति। जनपदे वयं मासे एकवारम् उपविशामः। जनपदगोष्ठी मासे एकवारं भवति। सम्पूर्णजनपदस्य वयम् अवलोकनं कर्तुं शक्नुमः, समीक्षां कर्तुं शक्नुमः। तु 12 गोष्ठ्याः भवन्ति जनपदस्य। विभागस्य मासद्वये एकवारं भवन्ति चेत् 6 गोष्ठ्यः भवन्ति। प्रान्तस्य वर्षे गोष्ठी चतुष्टयं भवन्ति। क्षेत्रस्य गोष्ठी
त्रयं भवन्ति, अखिल भारतीय स्तरस्य गोष्ठी द्वयं भवन्ति। एषा संरचना वयम् आनेतुं शक्नुमः वा स्वस्वक्षेत्रे अस्ति अपि वयं कुर्मः अपि, किन्तु एतद् दृढीकरणार्थं नियमितं यदि वयम् आगच्छति चेत् अस्माकं स्वभावे आगच्छति सर्वेषाम्। अग्रिम घटकः अस्माकं विकासखण्डः। तो विकासखण्डस्य पाक्षिकम् उपवेशनं कर्तुं शक्नुमः। पाक्षिक उपवेशने यदि विकासखण्डे वयम् उपविशामः तो वर्षे कति वारम् उपवेष्टुं शक्नुमः? 24 वारम् उपवेष्टुं शक्नुमः। इतोपि अग्रे गच्छामः किञ्चित्, यत्र ग्राम पंचायत अस्ति वा ग्रामः अस्ति तत्र वर्षे 42 वारं गोष्ठ्यः भवन्ति। तो यदि 42 वारं ग्रामस्य घटकाः उपविशन्ति वा ग्राम पंचायत घटकाः उपविशन्ति, या तदुपरि ब्लॉक जनाः पाक्षिक गोष्ठी भवति और जनपदे मासिक गोष्ठी भवति, तर्हि निश्चयेन अस्माकं दृढीकरणविषये आग्रहः बहु सम्यक् भवितुमर्हति। वयं कुर्मः अपि आग्रहः। तो सर्वेषाम् एतत् सर्वं वयं कारणं किं, सङ्घटनशास्त्रस्य पुस्तकं तु न भवति, वयं जानीमः, अनुकरणमेव भवति। श्रुत्वा दृष्ट्वा एव वयं पालनं कुर्मः। एषा श्रुतिपरम्परा यथा वेदे उक्तम् अस्ति तथैव सङ्घटने अपि अस्ति। कर्ताडनं न करणीयम्। उदाहरणार्थं कुत्र लिखितमस्ति किन्तु न कुर्वन्ति, तस्य प्रश्ने कारणं किं? तो ज्येष्ठानां चिन्तनम् अस्ति कि वयं वदामः अस्माकं कौटुम्बिकी पद्धतिः अस्ति, तो कौटुम्बे कर्ताडनं न भवति। यदि ज्येष्ठाः किमपि वदति चेत् कनीयांशाः किमपि कर्ताडनं न कुर्वन्ति। समये समये ज्येष्ठाः बोधनं कुर्वन्ति, सर्वेषां प्रोत्साहनं न कुर्वन्ति, तस्य स्खलनं न भवेत्, अहङ्कारः जागृतः न भवेत्, इगो न आगच्छेत्। कर्थनस्य अस्माकं कौटुम्बिकी पद्धतिः। तो एषा गणः पद्धतेः उपरि अपि आग्रहं कुर्यात्। वयं सर्वे मिलित्वा कुर्मः। पद्धतेः आग्रहः अपि भवेत्, बहु अनिवार्यमस्ति। कार्यपद्धतिः आग्रहः यदि अस्ति तर्हि निश्चयेन दृढीकरणं बहु व्यवस्थितं भवितुम् अर्हति। अस्मिन् द्वितीयमस्ति कार्यकर्तॄणाम् आनयनं। तो आनयन विषये तो वयं शिबिराणि, विभिन्न आयामः, विभिन्न द्वाराणि, इदानीं ज्येष्ठाः वदन्ति 11 कार्यविभागाः व 7-8 आयामाः प्रकल्पाः और काले काले निर्मीयमाणाः सन्ति। कश्चन मम कृते ह्यः ज्येष्ठाः वदन् आसीत् आहूय कि अस्माकं गोष्ठी अपेक्षिताः 22,900 जनाः, 922 जनाः 922 इति अपेक्षिताः, उपस्थिताः 500 व 450 जनाः अत्र उपस्थिताः। 50% उपस्थिति वधु 50% अस्ति। अग्रे अत्र किञ्चित् द्विधा कर्तुं शक्नुमः वा? तत्सा किम् उक्तवान्, किं कर्तुं शक्नुमः तद् अहं न वदामि, कारणं निर्णयप्रक्रिया भिन्ना। किन्तु इदानीम् एतत् स्वरूपम् अस्माकं वर्धमाना अस्ति। गोष्ठी मध्ये यदि कुत्रापि गोष्ठी करणीया अखिल भारतीया तो 1000 संख्या व्यवस्था करणीया। और 1000 जनाः आगच्छन्ति तो यस्य प्रान्तस्य सामर्थ्यम् अस्ति किञ्चित् ते कर्तुं शक्नुवन्ति, किन्तु यस्मिन् प्रान्ते कार्यस्य आरम्भः अस्ति ते तु कदापि गोष्ठीमपि स्वीकर्तुं न शक्नुवन्ति। व्यवस्था अपि तथा वयं दर्शयामः। तो अस्मिन् कारणं किं? तो आयामानां कार्यविभागानां समये समये उपवेशनं वर्गः अपि भवेत्। संगठनात्मक विषये तो वयं चिन्तनं कुर्मः, किन्तु विभिन्न कार्यविभागानां प्रशिक्षण विभागः अस्ति, विभिन्न वर्गाः, विद्युत् परिषद अस्ति, विभिन्न प्रकारस्य वर्गाः, महाविद्यालय कार्यम् अस्ति, तेषां कः केन मार्गेण केन द्वारेण आगच्छति अस्माकं समीपं, तस्य आनयनं तु सरलं, किन्तु तस्य संरक्षणं ध्येयम् एकमेव अस्ति, समानलक्ष्यम् अस्ति। तो समानलक्ष्यम् यदि अस्ति तो किञ्चित् मतभिन्नता भवति, किन्तु मतभिन्नता कारणात् मनभिन्नता यदि आगता तर्हि इतोपि समस्या पुनः भवति। पुनः प्रान्ते यदि गणे एव द्विधा स्थितिः दृश्यते तो कथं भविष्यति? तदर्थं संस्कृतभारती महत्वपूर्णा व्यक्तिना। तर्हि ध्येय तु कार्यविभागानां प्रशिक्षणं समये समये, आयामानां प्रशिक्षणं समये समये यदि भवति तर्हि निश्चयेन गुणवत्तावर्धनस्य वयम् आग्रहम् आनेतुं शक्नुमः। अनुवर्तनं प्रशिक्षणं जातं, किन्तु अनुवर्तनं किं? तो अस्माकं चिन्तनम् अनुवर्तनविषये अपि भवेत्।
यदि अनुवर्तनं नास्ति तो करणस्य कार्यस्य या स्थितिः इति व्यर्था। संपूर्ण परिश्रमं कृत्वा इदानीम् एतत् अत्र सम्यक् दृश्यते। अखिलभारतीयगोष्ठी अस्ति, 500 जनाः आगताः, 150 कुटुम्बाः आगताः, 250 प्रबन्धने सन्ति, किन्तु एतस्य अनुवर्तनं किं स्थानीयस्तरे? स्थानीय उदाहरणं वदन् अस्मि अहं कि 250 ये आगताः एतेषाम् अस्माकं हस्ते आनयनं कथं, रक्षणं कथं? सैलाब तु आगच्छति, किन्तु तस्य रक्षणं यस्मिन् विषये अपि अस्माकं सर्वदा कार्यं वयं निश्चयं कुर्मः, तस्मात् पूर्वम् अनुवर्तन विषये अपि चिन्तनं कुर्मः। नो चेत् एकवारं अभियानं स्वीकृतम्, अभियानं कृतं, किन्तु तस्य अभियानस्य अनुवर्तनं किम्? अनन्तरं पुनः सायो स्थितिः आगच्छति अस्माकं। तो अनुवर्तनविषये किञ्चित् अस्माकम् आग्रहः भवेत्। तो अनुवर्तनं कथं कर्तुं शक्नुमः? तो विभिन्न आयामाः कार्यविभागाः, यथा शिक्षणात्मकं समूहः अस्ति, अस्माकं समूहः यथा कृतमस्ति, बालकेन्द्रमस्ति, पत्राचार अस्ति, विद्यालयशिक्षा अस्ति, अत्र प्रशिक्षणविभागः अस्ति, एतत् सर्वं शिक्षणात्मकं। तो शिक्षणात्मक तो साप्ताहिकी कक्षा बालकेन्द्रस्य भवतु, साप्ताहिक मिलनकेन्द्रस्य भवतु। कारणं किम्? उत्तरदायित्वं यदा आगच्छति, कश्चन वदन् आसीत् मम कृते, कश्चन ज्येष्ठः माम् एकवारम् उक्तवान्, आहूय सा ज्येष्ठप्रचारकस्य कथां श्रावितवान्, अहम् आनन्देन श्रुतवान्। सा वदन् आसीत् कश्चन ज्येष्ठप्रचारकः कुत्रापि प्रवासार्थं गतवान्, सः उक्तवान् सङ्घटने महत्त्वपूर्णकार्यम् अस्ति प्रचारविभागस्य। यदि प्रचारं सम्यक् भवति तर्हि बहु सर्वं सम्यक् वयं कर्तुं शक्नुमः। सोशल मीडिया मध्ये वा प्रिंट मीडिया मध्ये, इलेक्ट्रॉनिक मीडिया मध्ये बहु सम्यक् व्यवस्थितं कर्तुं शक्नुमः। अग्रिमवर्षे तस्य दायित्वं परिवर्तितं, सम्पर्कविभागस्य आगतं। तो सः पुनः प्रवासार्थं गतवान्, तस्य पुनः सङ्घटने महत्त्वपूर्णकार्यं सम्पर्कविभागकार्यं। यावत्पर्यन्तं सम्पर्कविभागं सम्यक् न भविष्यति वयं किमपि साधितुमेव न शक्नुमः। कारणं किम्? अस्माकं कार्यं सर्वत्र गच्छेत्, तो सम्पर्कः करणीयः। तो महाविद्यालयेन सम्पर्कः भवतु, IT क्षेत्रे सम्पर्कः भवतु, चिकित्साक्षेत्रे सः सर्वं बोधितवान्। एक वर्षद्वयानन्तरं पुनः प्रशिक्षणविभागः तस्य पार्श्वे आगतः, पुनः प्रवासार्थं गतवान्। सङ्घटने महत्त्वपूर्णकार्यं प्रशिक्षणविभागः। कश्चन कार्यकर्ता उत्थाय पृष्टवान् कि महोदय भवान् गतवारम् आगतवान् आसीत्, तो प्रशिक्षणविभागः, पूर्वम् अनन्तरम् आगतवान् आसीत् सम्पर्कविभागः, इदानीम् आगतवान् आसीत् बालकेन्द्रं, तु महत्त्वपूर्णं सङ्घटने किमस्ति तद् वदतु। सः उक्तवान् यद् मम पार्श्वे उत्तरदायित्वम् आगतं तदेव महत्त्वपूर्णं। तो यदा मम पार्श्वे उत्तरदायित्वं भवति तदेव महत्त्वपूर्णं भवति, तो तत्तु वयम् अवधानं कुर्मः। किन्तु मम निवेदनमस्ति कि वयं यदा स्वगणे उपविशामः तो अस्माकं कृते तु सर्वे समानाः। कारणं किमस्ति? प्रचारविभागस्य कार्यवर्धनं भवति, सोऽपि संस्कृतभारत्याः कार्यमस्ति, प्रशिक्षणविभागस्य कार्यवर्धनं भवति, सोऽपि संस्कृतभारत्याः कार्यमस्ति। तो कथनस्य अस्याः कि अस्माकम् आयामानां कार्यविभागानां विषये अपि सर्वेषां चिन्तनं भवतु। केवलं मन्त्री अध्यक्ष सङ्घटनमन्त्रिणां चिन्तनं न, सर्वेषां चिन्तनं। तो सर्वस्पर्शी सर्वव्यापी अत्र वयं कर्तुं शक्नुमः। कार्यदानम् अनन्तरं वयं ये सम्पर्के आगच्छन्ति, वयं बहु उत्साहेन कार्यदानं यदा कुर्मः तो उत्साहः बहु भवति। कश्चन यदि सम्यक् सक्रियः द्रष्टा प्रथमवारं लब्धः, तो अब अस्माकं मनसि आगच्छति साक्षात् प्रान्तदायित्वे एव आनीतव्यमस्ति। एषा यदि प्रान्तदायित्वे भवति तदा एव प्रान्तं सम्यक् कर्तुं शक्नुमः, दायित्वं दद्मः। किन्तु तस्य निर्माणविषये अस्माकं चिन्तनम् अस्ति वा? तो निर्माणं कथं? तो द्विधा भवति। एक तो ज्येष्ठानां तस्य उपरि दृष्टि, तो अस्माकं गणस्य दृष्टिः भवेत् कि सा 5 वर्षाणाम् अनन्तरं कस्मिन् उत्तरदायित्वे आगच्छेत्, 6 वर्षाणां कस्मिन् उत्तरदायित्वे आगच्छेत्, तो तस्य निर्माणप्रक्रिया। द्वितीयं तस्य बोधः अपि तथा भवेत्। इदानीम् अद्यतन स्थितिः उत्तरदायित्वस्य घोषणा, ममपि दायित्वम् आगतं, कश्चन अपरः कार्यकर्ता तस्यापि उत्तरदायित्वं घोषितं, स मम समीपम् आगतवान्, किञ्चित् मार्गदर्शनं करोतु, अहं कार्यं कथं करोमि अखिलभारतीयस्तरे। अहम् उक्तवान् तत्तु अहमेव पृच्छामि, मार्गदर्शनं करोतु, अहं कथं कार्यं करिष्यामि अखिलभारतीयस्तरे। कथनस्य अस्याः कि दायित्वं व्यक्ति अनुसारं न आगच्छति,
दायित्वानुसारं व्यक्तेः निर्माणं भवति। तु वयं यदि वयं मिलित्वा अस्मिन् विषये किञ्चित् कार्यदानविषये अवलोकनं कृत्वा चिन्तयामः स्वस्वगणे तर्हि सम्यक् भविष्यति। गोष्ठी चर्चा सत्राणि कार्यशाला इत्यादि इत्यादि कार्यविवरणं यदस्ति अस्माकं तु गणनिर्माणस्य एकः प्रकारः। वयं लघु लघु दायित्वं दद्मः, भवान् एतत् पश्यतु, भवान् एतत् पश्यतु, भवान् एतत् पश्यतु। तो यदि किञ्चित् वयं विश्वासमपि स्थापयामः, सर्वं मया एव साधनीयमस्ति अस्मिन् विषये। द्वितीयमस्ति समाजे कार्यस्य प्रभावः यदि दृश्यते, वर्तमानस्थितिः तथा अस्ति, विभिन्न प्रकारस्य विमर्शाः चलन्ति इदानीं। संस्कृतजगति इतोपि अस्ति। कारणं किं, संस्कृतक्षेत्रे तु अस्माकं स्थितिः वयं पश्यामः अन्तः तद्रेव समन्वयस्य समस्या दृश्यते। तदर्थम् अत्रत्य समस्यां विमर्शविषये किं चिन्तनं, समाजस्य विषये किं कथनस्य यदि अस्माकं कार्यं व्यवस्थितमस्ति तो अनिवार्यं नास्ति कि सः संस्कृत तस्य मुखे अस्ति तदा एव सङ्घटने आगच्छेत्। तस्य योग्यता कुत्र अस्ति, सप्रतिभा कुत्र अस्ति, अन्यस्मिन् क्षेत्रे तस्य तु विविध क्षेत्रे अस्माकं कार्यस्य वर्धनं भवेत्। विभिन्न क्षेत्राणि सन्ति, तस्मिन् क्षेत्रेपि तस्य संस्कृतस्य चिन्तनं वयं वदामः सर्वेपि मिलित्वा संस्कृते सर्वं निहितमस्ति, ज्ञान भण्डार एतत् सर्वमस्ति। किन्तु कथनेन न, वयं संस्कृतभारतीद्वारा कस्मिंश्चित् प्रान्ते, कस्मिंश्चित् जनपदे, कस्मिंश्चित् विभागे एकं मोडेल् स्थापयामः, कृत्वा दर्शयामः कि अत्र किम् अस्ति। तो किम् अस्ति इत्युक्ते अन्ये सर्वे सङ्घटनकार्यं कुर्वन्ति, केचन लेखनकार्यं कुर्वन्ति, केचन विभिन्नकार्याणि कुर्वन्ति। कथनस्य आशा कि अस्माकं सर्वत्र गमनं भवेत्, संस्कृतं सर्वत्र और संस्कृतं सर्वेषां। चिकित्सा क्षेत्रं यदि अस्ति तो चिकित्सा क्षेत्रे अपि ये MBBS कुर्वन्ति, व आयुर्वेद शास्त्रं पठितवन्तः व न पठितवन्तः, केवलं शास्त्रज्ञानम् अस्ति, तेषामपि उपवेशनं, सेमिनार्, कार्यशाला इत्यादि इत्यादि विभिन्नप्रकारेषु वयं चिन्तनं कर्तुं शक्नुमः। धर्मशास्त्रज्ञाः सन्ति, व नैयायिकाः सन्ति, व लॉ ये LLB कृतवन्तः, व LM कृतवन्तः, एतेषामपि कार्यशाला विभिन्नप्रकारस्य चिन्तनं वनस्पतिविज्ञाने येषां गतिः अस्ति। एवं किञ्चित् वयं किञ्चित् नवाचारः नूतनम् अस्माभिः साधनीयं, तदा किञ्चित् समाजे प्रभावः भविष्यति। तो एतत्तु अवत् कार्यस्य प्रभावः, सङ्घटनात्मक प्रभावः, किन्तु कार्यकर्तुः प्रभावः तु कार्यकालात् आगच्छति। गुणवृद्धिः, गुणवत्ता विस्तारः तु कार्यकर्ता समये समये काले काले स्त्रानुसारं तेषां प्रशिक्षणम्, अभ्यासवर्गः, नैपुण्यवर्गः इत्यादि इत्यादि तस्मिन् विषये अस्माकं चिन्तनं यदि भवति चेत् उत्तमम्। इदानीं वयम् अस्माकं गोष्ठ्याः गीतं यदासीत् अवनितलं पुनरवतीर्णा स्यात्, अत्रैव अस्माकं लक्ष्यमस्ति। अहिमगिरेः शृङ्गं व्यक्तिगीतं यदुक्तं तत्रपि अस्ति। तु गीतमपि यदि वयम् अवलोकनं कुर्मः तो एतत् सर्वं कथं साधयामः, यदा वयं किञ्चित् विचारं कुर्मः तदा। पुनः व्यक्तिकवार्तालापः, मुक्तता परस्परम् अस्माकं मध्ये भवेत्, चर्चा सङ्घटनकार्ये, सङ्घटनविषये, प्रवासविषये, योजनाविषये। तो योजना यदा वयम् उपविशामः तो योजना समये चर्चा करणीया। कार्यस्य योजना वा, कार्यक्रमस्य योजना वा, कार्यकर्तृयोजना वा, कार्यभूयोजना वा तदपि अस्ति। कार्यभूयोजना अपि करणीया, अनिवार्यं नास्ति कि न सम्पूर्ण प्रान्ते उक्तम् अस्ति कार्यम् अस्माभिः इदानीमेव गन्तव्यम्, अनिवार्यं नास्ति। तस्य जनपदस्य स्थितिः कथम् अस्ति, समयकालपरिस्थितिः किं चलति तत्रत्य। यदि एवं नास्ति कि तत् सम्भाषण शिबिरद्वारा एव तस्मिन् जनपदे कार्यं भविष्यति, कदाचित् गीताशिक्षण केन्द्रद्वारा भवेत्, कदाचित् सम्भाषण सन्देश पत्रिका द्वारा भवेत्। तो एवं यदि वयं किञ्चित् विचार्यामः तो आहत्य अस्माकं कार्यविभागानाम् आयामानां कार्यवर्धनमपि भविष्यति, कार्यकर्तॄणां नियोजनमपि भविष्यति और अधिकाधिक उत्तरदायित्वम्। इदानीं प्रान्तसम्मेलनम् अस्ति अस्मिन् वर्षे, तो प्रान्तसम्मेलने
दायित्वतां कार्यकर्तॄणां प्रांत सम्मेलनं तु उत्तरदायित्वं लघु उत्तरदायित्वम् अनिवार्यं नास्ति। यदा कदा वयं संकोचमपि अनुभवामः कि एषा ज्येष्ठा अस्ति एनं ग्रामस्य दायित्वं कथं दद्मः। तु अहम् इदानीम् एकस्मिन् प्रान्ते प्रवासार्थं गतवान्, कश्चन ज्येष्ठः मां मिलितवान्। अहं तं पृष्टवान् कि महोदय इदानीं भवतः दायित्वं किमस्ति? तर्हि तेन उक्तम् अहम् इदानीं 5 ग्रामाणां कार्यं पश्यामि। पूर्वं सः प्रान्तदायित्वे आसीत्, अखिल भारतीय दायित्वे आसीत्, इदानीं 5 ग्रामाणामेव कार्यं पश्यति तस्य। वर्तमाने महाकौशल प्रान्ते उदाहरणं तु कथनस्य अस्याः कि ज्येष्ठः अस्ति, दायित्वं तथा दद्मः तु तस्य कृते आत्मग्लानिः न भवेत्। दायित्वविषये तस्य एवं सन्तोषः कि अस्तु यावत् अस्ति तावत् वयं कुर्मः। तु व्यवस्थितं सर्वेषाम् इति मम आग्रहः अस्ति, निवेदनम् अस्ति। वयम् इतः गच्छामः तो इतः यत्किमपि स्वीकृत्य गच्छामः स्वक्षेत्रं प्रति, तो तत् अन्तिमम् अस्माकं विस्तारकपूर्णकालिकानाम् आनयनम् और तेषां संरक्षणम्। अब अस्माकं महामन्त्रिणः सूचना आसीत् कि अल्पकालीन विस्तारक कार्यविस्तारविषये किञ्चित् चिन्तनं कर्तुं शक्नुमः। तो अल्पकालीनपि आनयन्तु और पूर्णकालिकपि आनयन्तु। और भवन्तः ये सेवानिवृत्ताः भवन्ति व BRS स्वीकुर्वन्ति व 1 वर्षस्य वर्षद्वयस्य विरामं स्वीकृत्य वानप्रस्थिरूपेण अपि यदि आगच्छन्ति तर्हि उत्तमं भविष्यति। वयं किञ्चित् कृत्वा दर्शयामः। सर्वेषां सहयोगस्य अपेक्षा अस्ति, सर्वेषाम् आशीर्वादस्य अपेक्षा अस्ति। भवतां सर्वेषां स्नेहेन अहमस्मिन् दायित्वे आगतवान् अस्मि। भवन्तः सर्वे मिलित्वा वयं सर्वेपि मिलित्वा कार्यं कुर्मः इति सर्वेषाम् आशीर्वादः इति उक्त्वा ब्रवामि। नमस्कारः, नमो नमः। कल्याणमन्त्रः अहं प्रथमां पङ्क्तिं वदामि, अनन्तरं सर्वे मिलित्वा वदामः। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। गुरु वृंदावन दर्शन मात्रान, गुरु वृंदावन दर्शन मात्रान, जीवन संजीवन, जीवन संजीवन, जीवन संजीवन, जीवन संजीवन। गुरु वृंदावन, गुरु वृंदावन, गुरु वृंदावन दर्शन मात्रान, जीवन संजीवन, जीवन संजीवन, जीवन संजीवन।
सुधीन्द्र सद्गुरु निरंजन श्री सुधीन्द्र सद्गुरु निरंजन शरणागत जन दुख भंजन जीवन संजीवन जीवन संजीवन जीवन संजीवन जीवन संजीवन सद्गुरु चित्तन मायापुरी सदन सद्गुरु चित्तन परम पावन गुरु वृंदावन परम पावन गुरु वृंदावन शांति समाधान आनंद घन शांति समाधान आनंद घन गुरु कृपे न मिलता श्री हरि दर्शन